ओम श्री दुर्गायै नमः। अथ श्री दुर्गा सप्तशती प्रथमोऽध्यायः। विनियोगः। ओम प्रथम चरित्रस्य ब्रह्मा ऋषिः, महाकाली देवता, गायत्री छन्दः, नन्दाशक्तिः, रक्तदन्दिका बीजम्, अगनिस्तत्त्वं, ऋग्वेदः स्वरूपं। श्री महाकाली प्रीत्यर्थे प्रथम चरित्र जपे विनियोगः। अथ ध्यानम्। ओम खड्गं चक्रगदेषु चाप परिघान्, शूलं भुसुण्डीं शिरः, शङ्खं सन्दधतीं करैस्त्रिनयनां, सर्वाङ्गभूषावृतां, नीलास्मद्युतिमास्य पाद्यदशकां, सेवे महाकालिकां, यामस्तौत्स्वपिते हरो कमलजो, हन्तुं मधुं कै। ओम नमश्चंडिकायै। ओम ऐं मार्कंडेय उवाच। सावर्णिः सूर्यतनयो यो मनुः कथ्यतेष्टमः, निशामय तदुत्पत्तिं विस्तराद्गरतो मम, महामायानुभावेन यथा मन्वन्तराधिपः, सा बभूव महाभागः सावर्णिस्तनयो रवेः, स्वारोजसेन्तरे पूर्वं चैत्रवंश समुद्भवः, सुरथो नाम राजा भूत समस्ते क्षितिमण्डले, तस्य पालयतः सम्यक् प्रजापुत्राः न्योसरान्, नृभूशत्रो भूपाः कोला विध्वंसनिस्तदा, तस्य तैर्भवत् युद्धम् अतिप्रबलदण्डिनः, न्यूनैरप्सितैर्युद्धे कोला विध्वंसभिर्जतः, ततः सुपुरमयातो निर्देशाधिपो भवत्, आक्रान्तः सा महाभागास्तैस्तदा प्रबलारिभिः, अमात्यैर्भलभिर्दुष्टै दुर्बलस्य दुरात्मभिः, कोशो बलं चापहृदं तत्रापि स्वपुरे ततः, ततो मृगया व्याजेन हृत्स्वाम्यः स भूपतिः, एकाकी है मारुह्य जगाम गहनं वनं, सा तत्राश्रम मद्राक्षीद दुजवर्यस्य मेधसः, प्रशान्तस्वापदाकिरणं मुनिशिष्योपशोभितं, तस्थौ कश्चित् कालं च मुनिना तेन सत्कृतः, इतश्चेतस्य विचरस्तस्मिन् मुनिवराश्रमे, सोचिन्तयत्तदा तत्र ममत्वाकृष्टचेतनः, मत्पूर्वैः पाल्पं पूर्वं मया हीनं पुरं हि तत्, मद्भृत्यैस्तैरसद्भृत्यैः धर्मतः पाल्यते न वा, न जाने सा प्रधानो मे सूरहस्ति, मम वैरवंशं यातः कान् भोगानुपलप्स्यते, ये ममानुगता नित्यं प्रसादधन भोजनैः, अनुवृत्तिं ध्रुवं त्यज्य कुर्वन्त्यन्नमहीभृताम्, असम्यग्व्ययशीलैस्तैः कुर्वद्भिः सततं व्ययं, सञ्चितः सोऽति दुःखेन क्षयं कोशो गमिष्यति, एतच्चानिच्य सततं चिन्तयामास पार्थिवः, तत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्श सः, सा पृष्ठस्तेन कस्त्वं भो हेतुश्च गमनेऽत्र सशोकयो कस्मात् त्वं दुर्मनायो लक्ष्यसे, इत्याकर्णवचस्तस्य भूपतेः प्रणयोदितं, प्रत्युवाच तं वैश्यः प्रश्रया वनतो नृपं, वैश्य उवाच। समाधिर्नाम वैश्योऽहम् उत्पन्नो धीर्नां कुले, पुत्रदारै निरस्तस्य धनलोभाद साधुभिः, विहीनस्य धनैर्दारै पुत्रैरादाय मे धनं, वनमभ्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः, सोऽहं न वेद्मि पुत्राणां कुशलात्मिकां, प्रवृत्तिं स्वजनानां च दाराणां चात्र संस्थितः, किं नु तेषां गृहे क्षेमं नु किं नु साम्प्रतं, कथं किं नु ते सद्वृत्ता दुर्वृत्ताः, किं नु मे सुताः। राजोवाच। योनिरस्तो भवाल्लुब्धैः पुत्रदादाधिभिर्धनैः, तेषु किं भवतः स्नेहम् अनुबध्नामि मानसं। वैश्य उवाच। एवमेतद्यथा प्राह भवान् समुद्गतं वचः, किं करोमि न बध्नाति मम निष्ठुरतां मनः, ये हि सन्त्यज्य पितृस्नेहं धनलुब्धैः निराकृतः, पतिसुजनहार्दं च हार्दित्ते सेवतमि मनः, किमेतन्नाभिजानामि जानन्नपि महामते, यत्प्रेम प्रवणं चित्तं विगुणेष्वपि बन्धुषु, तेषां कृते मे निःश्वासो दुर्मनस्य च जायते, करोमि कियन्न मनस्तेषु प्रीतिष्निष्ठरम्। ततस्तौ सहितो विप्रतं मुनिसमुपस्थितौ, समाधिर्नां वैश्यौ सौ सच पार्थिव सत्तमः, कृत्वा तु यथान्याहं यथार्हं तेन संविदम्, उपविष्टौ कथाः कश्चित् चक्रतो वैश्य पार्थिवो। राजो उवाच। भगवस्त्वामहं प्रष्टुमिच्छामेकं वदस्व तत्, दुःखाय न मे मनसा स्वचित्ता यत्ततां विना, मम त्वं गतराजस्य राजाङ्गे सुखिलेष्वपि, जानतोऽपि यथाज्ञस्य किमे तन्मुनिसत्तम, अयं च निकृतः पुत्रैः दारैर्भृत्यैस्तथोञ्जितः, स्वजनेन च सत्यक्तेषु हार्दित्यथाप्यति, एवमेषस्तथाहं द्वाप्यन्ते दुःखितौ, दृष्टदोषेऽपि विषये मत्वा कृष्णमानसौ, यन्मोहो ज्ञानिनोरपि ममास्य च भवत्येषा विवेकान्धस्य मूढथा। ऋषिर् उवाच। ज्ञानमस्ते समस्तस्य जन्तोर्विषये गोचरे, विषयश्च महाभाग याति चैवं पृथक् पृथक्, दिवान्धाः प्राणिनः केचिद् रात्रावन्धास्तथा परे, केचिद् दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः, ज्ञानिनो मनुजाः सत्यं किं तु तेन हि केवलं, यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः, ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां, मनुष्याणां च यत्तेषां तुल्यमन्यथोभयो, ज्ञानेऽपि सति पश्येत
पतितान् पतंगाक्ष वचंचुषु कणमोक्षान् धृतान् मोहान् पीड्यमानान् अपि क्षुधा मानुषा मनुज व्याघ्र साभिलाषा श्रुतान् प्रति लोभा प्रत्युपकाराय नन्वेतान् किं न पश्यसि तथापि ममतावर्ते मोहगर्ते निपातिताः महामाया प्रभावेण संसार स्थितिकारिणा तन्नात्र विस्मयः कार्यो योग निद्रा जगत्पते महामाया हरेश्चैषा तया सम्मोहिते जगत् ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रेक्षति तया विदुषते विश्वं जगदेचराचरं शैषा प्रसन्ना वरदानडां भवति सा विद्या परमा मुक्तिर्हेतुभूता सनातनी संसार बंधु हेतुश्च सैव सर्वेश्वरेश्वरी राजो उवाच भगवान का ही सा देवी महामायेति यां भवान बब्रीत कथम उत्पन्ना सा कर्मास्याश्च किं दुज यत् प्रभावा च सा देवी यत् स्वरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि तत्तो ब्रह्मविदाम्बर ऋषिर उवाच नित्येव सा जगन्मूर्तिस्तया सर्वमिदं ततं तथापि तत्समुत्पद्य बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थम् आविर्भवति सा यदा उत्पन्नेस्तदा लोके सा नित्यापि विधीयते योग निद्रां यदा विष्णुर्जगत्ते कारणविकृते आस्तीर्य शेषं भजत कल्पान्ते भगवान् प्रभु तदा द्वावसुरो घोरो विख्यातो मधुकैटभो विष्णुकर्णमलोद्भूतो सनाभिकमले विष्णोः स्थितो ब्रह्मा प्रजापतिः दृष्ट्वा तावसुरो चोग्रो प्रसूतं च जनार्दनं तुष्टाव योग निद्रां तामेकाग्र हृदय स्थितः विबोधनार्थाय हरेर्हरिनेत्रकृतालयां विश्वेश्वरीं जगद्धात्रीं स्थित संहारकारिणीं निद्रां भगवतीं विष्णु अतुलां तेजसः प्रभु ब्रह्मोवाच त्वं स्वाहा त्वं सुधा त्वं हि वखट्कारः सुरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्यायानुच्चार्या विशेषतः त्वमेव संध्या सावित्री त्वं देवी जन्नी परा त्वयि तद्धार्यते विश्वं त्वयि तत्सृज्यते जगत् त्वयि तत्पाल्यते देवी त्वमत्सन्ते च सर्वदा विसृष्टौ सृष्टिरूपा च स्थितरूपा च पालने तथा संहृत रूपान्ते जगतोस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवती महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्त्रय गुणत्रय विभावनी कालरात्रि महारात्रि मोहरात्रिश्च दारुणा त्वं स्त्रीस्त्वं ईश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्तिः शान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शंखिनी चापिनी बाण भुषुंडी परिघायुधा सौम्या सौम्यतरा से स सौम्यभिस्तुति सुंदरी परापराणां परमा त्वमेव परमेश्वरी यच्च किंचित् क्वचिद् वस्तु सत्सद्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा येया त्वया जगत् सृष्टा जगत्पात्कृत्यो जगत् सोऽपि निद्रावसंनीतः कस्त्वां स्तोतुमिहेश्वरः विष्णुः शरीरग्रहणम् अहमीशानम् एव च कारितास्ते यतो तस्त्वां कः स्तोतुं शक्तिमान् भवेत् सा त्वमित्थं प्रभावैश्वर्युदारैर्देवी संस्तुता मोहयितो दुराधर्षावसुरो मधुकैटभौ बोधस्य क्रियतामस्य हन्तुमेतो महासुरो ऋषिर् उवाच एवं स्तुता तदा देवी तामसी तत्र वेधसा विष्णोः प्रबोधनार्थाय निहन्तुं मधुकैटभो नेत्रस्या नासिका बाहो हृदयेभ्यस्ततो रसः निर्गम्य दर्शने तस्थो ब्राह्मणो व्यक्तजन्मनः उत्तस्थो च जगन्नाथस्तया मुक्तो जनार्दनः एकार्णवे हि शयनात् ततः सा ददृशे च तौ मधुकैटभौ दुरात्माने अतवीर्य पराक्रमौ क्रोधरक्ते छलावत्तुं ब्राह्मणजनतोद्दमौ समुत्थाय तथास्ताभ्यां युधे भगवान् हरिः पंचवर्ष सहस्राणि ब्राहुप्रहरणो विभुः तौ अपि अतिबलोन्मत्तो महामाया विमोहितो उक्तवन्तो वरोस्मत्तो व्रियतामिति केशवं श्री भगवान् उवाच भवेताम् अद्य मे तुष्टौ मध्याबुभावपि किमन्येन वरेणात्र एतावद्धिवृतं मम ऋषिरुवाच वञ्चिताभ्याम् इति तथा सर्मापोमयं जगत् विलोक्यताभ्यां विदितो भगवान् कमलेक्षणः आवां जहिन्यत्रोर्वी सलिलेन परिप्लुता ऋषिरुवाच तथेत्युक्ता भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैच्छिन्ये जघने श्रीसीतयोः एवमेषा समुत्पन्ना ब्राह्मणा संस्था स्वयं प्रभावमस्या देव्यास्तु भूयः शृणु वदामि ते ऐं ओम जय जय श्री मार्कंडेय पुराणे सावर्णिके मनवंतरे देवी महात्म्ये मधुकैटभवधो नाम देव्यार्पणमस्तु महाकाल्यै नमः। क्या कह रहे थे भैया? विष्णु ऋषि श्री हाँ, महालक्ष्मी देवता उष्णिक छंदा शाकंभरी शक्ति दुर्गा बीजं वायुस्तत्वं यजुर्वेदस्वरूपं श्री महालक्ष्मी प्रीत्यर्थं मध्यम चरित्रयोगा। अथ द्वितीयोऽध्यायः। ओम मध्यम चरित्रस्य विष्णु ऋषि महालक्ष्मी देवता उष्णिक छंदा शाकंभरी शक्ति दुर्गा बीजं वायुस्तत्वं यजुर्वेदस्वरूपं श्री महालक्ष्मी प्रीत्यर्थं मध्यम चरित्र जपे विनियोगः। अथ ध्यानम्। ओम अक्षस्त्रक परसुं गदेशकुलिशं पदमं धनुस्कुण्डिकां दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुराभाजनं शूलं पाशसुदर्शने च दधतीं हस्तैः प्रसन्नाननां
सेवेशैर्भमर्दिनीमिह महालक्ष्मीं सरोजस्। ओम ह्रीं ऋषिरुवाच देवासुरं भूतयुद्धं पूर्णमब्धशतं पुरा महिषेसुराणामधिपे तत्रासुरैर्महावीर्यं देवसैन्यं पराजितं जित्वा च सकलान् देवान् इन्द्रो भून् महिषासुरः तथा पराजिता देवाः पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रेष गरुडध्वजौ यथावृतं तयोस्तद्दुन्महिषासुरचेष्टितं त्रिदशा कथयामासुरदेवाभिभव विस्तरं सूर्येन्द्राग्निलेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारान् स्वयमेवाधितिष्ठति स्वर्गान् निराकृताः सर्वे तेन देवगणाभिभूय विचरन्ति यथा मर्त्या माहिषेण दुरात्मन एतद्वः कथितं सर्वं ममरारिविचेष्टितं शरणं वा प्रपन्नास्मो वधस्य विचिन्तिताम् इत्थं निशम्य देवानां वचांसि मधुसूदनः चकारकोपं सम्भुश्च भ्रुकुटीकुटिलाननौ ततोऽतिकोपपूर्णस्य चक्रिणो वदनात् ततः निश्चक्रां महत्तेजो ब्रह्मणः शङ्करस्य च अन्येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेजस्तच्चैकं समगक्षत अतीव तेजसः कूटं ज्वलन्तमिव पर्वतं ददृसृस्ते सुरास्तत्र ज्वाला व्याप्तदिगन्तरम् अतुलं तत्र तत्तेजः सर्वदेव शरीरजम् एकस्थं तद्भून्नाली व्याप्तलोकत्रयं तुखा यद्भूक्षां भवं तेजस्ते नाजायत तन्मुखं याम्येन चा भवन केशा बाहुवो विष्णु तेजसा सौम्येन वारुणेन च जङ्घोरुणतम्बस्तेजसा भुवः ब्रह्मणस्तेजसा पादौ तदुङ्गुल्योर्कतेजसा वसूनां च कराङ्गुल्यः कौबेरेण च नासिका तस्या सुदन्ताः सम्भूता प्रजापतेन तेजसा नयनत्रितयं यज्ञे तथा पावक तेजसा भ्रुवौ च सन्धयोस्तेजः श्रवणावन्यस्य च अन्येषां चैव देवानां सम्भोस्तेजसां शिवां ततः समस्तदेवानां तेजोरासमुद्भवां तां विलोक्यमुदं प्रापुरमरा महिषार्दिताः शूलं शूलादुनिष्कृष्य ददौ तस्यै पिनाकधृक् शङ्खं च वरुणः शक्तिं ददौ तस्यै हुतासनः मारुतो दत्तवाश्चापं बाणपूर्णे तथैखुदी वज्रम् इन्द्रः समुत्पाद्य कुलिसादमराधिपः ददौ तस्यै सहस्राक्षौ घण्टामयिरावतात् गजात् कालदण्डाद्यमो दण्डं पासं चाम्बुपतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्माकमण्डलुं समस्तरोमकोपेषु निजरश्मीन् दिवाकरः कालश्च दत्तवान् खड्गं तस्याश्चर्म च निर्मलं क्षीरोदश्चामलं हारमजरे च तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु नुपुरौ विमलौ तद्वग्रवेयैकमुत्तमम् अङ्गुलीयकरत्नानि समस्तासु अङ्गुलीषु च विश्वकर्मा ददौ तस्य परशुं चाति निर्मलम् अस्त्राणि अनेकरूपाणि तथा भेद्यं च दंसनम् अमलान् पङ्कजां मालां शिरस्सु चापरम् हिमवान् वाहनं सिंहं रत्नानि विविधानि च ददाौ शून्यं सूर्यापानपात्रं धनाधिपः शेषश्च सर्वनागेशो महामणिविभूषितं नागहारं ददौ तस्यै धत्तेयः पृथिवीमिमाम् अन्यैरप्सुरैर्देवीं भूषणैरायुधैस्तथा सम्मानितान्नादोच्चैसाट्टहासं मुहुर्मुहुः तस्यानादेन घोरेण कृत्समा पूरितं नभः अमायाताति महता प्रसुब्धो महान् भूत् चक्षुभुः सकला लोका समुद्राश्च कंपिरे चचार वसुधा चेलु सकलाश्च महीधरा जयति देवाश्च मुदा तामूचुः सिंहवाहिनीं तुष्टोर्मुनैश्चैनां भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तं सक्षुब्धं त्रैलोक्यमम्रारय सन्नद्धाखिलसैन्यास्ते समुतस्थो रुदायुधाः आह किमेदिति क्रोधादाभास्य महिषासुरः अभ्यधावत्तं शब्दम् अशेषैर्सुरैर्वृतः पादाक्रान्त्यानद्भुवं किरीटोल्लिखिताम्बरं शोभिताशेषपालनां धनुर्जान् सुनेनताम् शस्त्रास्त्रैर्बहुधा मुक्तैरादिपतिदिङ्गतरं महिषासुरसेनानिश्चिक्षुराख्यो महासुरः ययुधे चामरश्चान्ये चतुरङ्गबलान्वितः रथानां युधे षड्भिर् अयुद्धितायुतानां च सहस्रेण महाहनुः पञ्चाशद्भिश्च युन्योतैर्शिलोमा महासुरः अयुतानां शतैर्षड्भिर्बाष्कलो युधे रणे गजवाजसहस्रौघैरनेकैः परिवारितः वृतोर्थानां कोट्या च युद्धे तस्मिन् युद्धत बिडालाख्योतानां च पञ्चाशद्भिर्था युधैः युधे संयुगे तत्र रथानां परिवारितः अन्ये च तत्रायुतसो रथनागहयैर्वृताः युधो संयुगे देव्या तत्र महासुरा कोटिकोटिसहस्रैस्तु सरथानां दन्तिनाथता हयानां च वृतो युद्धे तोमरैर्भिन्दुपालैश्च शक्तिर्भिर्मुसलैस्तथा युधुः संयुगे देव्या खड्गै परशुपट्टिसै केचित् चिक्षुभु शक्ति केचित् पाशास्तथा परे देवीं खड्गप्रहारैस्तु ते तां हन्तुं प्रचक्रमु सापि देवी ततस्तानि शस्त्राणि चण्डिका लीलयो प्रचिक्षेद निशस्त्रास्त्रवर्षिणी अनायस्तानना देवी स्तूयमाना सुरर्षिभिः चचारासुरसैन्येषु वनेषु हुतासनः निःश्वासान् मुमुचे यास्य युध्यमाना रणेऽम्बिका तायैव सद्या सम्भूता गणाः शतसहस्रशः
युधुस्ते परशुभिर्बिन्दिपालासि पट्टसैः नाशयन्तो सर्वगणान् देवान् अवदन्तान् पटहान् गणाः शङ्करस्थापरे मृदङ्गास्तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिर्विष्टभिः खड्गादिभिः सत्सो निजघान महासुरान् पातयामाश्चैवान्यान् घण्टासून् विमोहितान् असुराभिपासेन बद्ध्वा चान्यान् निकर्षयत् केचिद्युधा कृतास्तीक्ष्णे खड्गपातैस्तथा परे विपोधिता निपातेन गदयाभिषेरते बेमुश्च केचिद् रुधिरं मुसलेन भृशं हताः केचिन्न प्रीता भूमौ भिन्नाशूलेन वक्षसि सेनानुकारिणः प्राणान् मुमुचस्त्रिदसार्दनाः केशाश्चिद् बाहवश्चिन्नाश्चिन्नग्रीवास्तथा परे विच्छिन्न जङ्घास्तु परे पेतुरुभ्यां महासुराः एकबाहवः क्षिक्षरणा कबन्धा युधेर्देव्या गृहीतः परमायुधाः कबन्धाक्षिन्नशिरसा खड्गशक्तिष्टिपाणयः तिष्ठ तिष्ठेति भासन्तो देवी मन्ये महासुराः पातितैरथनागाः सुसुरैश्च वसुन्धरा आगम्या सा भवत्तत्र यत्रा भूत्समहारणः सौनितौघा महानद्यः सद्यस्तत्र प्रसुस्रवुः मध्ये चासुरसैन्यस्य वारणां सुरवाजिनां क्षणेन्तन् महासैन्यं सुराणां तथाम्बिकां निन्नेक्षयं तथा वह्निस्त्रिणदारुमहाचयं स च सिंहो देव्या गणेशतैस्तत्रं कृतं युद्धं महासुरैः यथैषां तु तुर्सदेवाः पुष्पवृष्टिमुचोदिपि ओम। जय जय श्री मार्कंडेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये महिषासुर सैन्यवधो नाम देव्यार्पणमस्तु देव्यार्पणमस्तु। महाकाल्यै नमः, लक्ष्मी नमः, सरस्वत्यै नमः। चरणारविन्दम् श्री गणेशाय नमः। अथ तृतीयोऽध्यायः ध्यानम्। ओम उद्यद्भानुसहस्रकान्तिमरुण क्षौमां शिरोमालिकां रक्तालिप्तपयोधरां जपवटीं विद्यामभीतिं हस्ताब्जैर्दधतीं त्रिनेत्रबिलसत् वक्त्रारविन्दस्त्रियं देवीं बद्धहिमांशुरत्नमुकुटां वन्दे रविन्द। ओम ऋषिरुवाच निहन्यमानं तत्सैन्यम् अवलोक्य महासुरः सेनानिश्चिक्षुरः कोपाद्ययो योद्धमथाम्बिकां स देवीं सर्वर्षेण वोर्षसमरे सुरः यथा मेरुविणे शृङ्गं तोयवर्षेण तस्य क्षित्वा ततो देवी लेलेयो सरोत्करान् जघान्तुर्गान् बाणैर्यन्तारं च उवाजिनां चिक्षेद च धनु सद्योध्वजं चाद समुत्सृतं सक्षिन्न धन्वा बिरथो हतात्सो हत्सारथिः अभ्यधावत्तां देवीं खड्गचर्मधरो सुरः सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धनि आजघान भुजे सभ्ये देवीमुप्यति वेगवान् तस्याः खड्गो भुजं प्राप्य पफालनिप्रणन्दन ततो जग्राहशूलं च कोपादरुणलोचनः जाजुल्यमानं तेजोभिरभिबिम्बमिवाम्बरात् दृष्ट्वा तदा तच्छूलं देवीं शूलं मुञ्चत तत्शूलं सद्धातेन नीतं च महासुरः हते तस्मिन् महावीर्ये महिषस्य चमूपतौ आजगाम गजारूढश्चामरस्त्रिदशार्दनः सोऽपि शक्तिमुमोचाथ देव्यास्तामम्बिका द्रुतं हुङ्काराभियता भूमौ पातयामास सप्रभां भगनां शक्तिं निपातितां दृष्ट्वा क्रोधसमन्वितः चिक्षेप चामरः सूनं वाणैस्तरपि साक्षिणत् तदा सिंहासमुत्पत्य गजकुम्भान्तरे स्थितः वायुद्धेन युधे तेनोच्चैस्त्रिदशारिणाः युध्यमानौ ततस्तौ तु स्मान् गामहि गतौ योधाते संरब्धौ प्रहारैरतिदारुणैः ततो वेगात् खमुत्पत्य निपत्य च मृगारिणा करप्रहारिणस्त्रिश्चामरस्य पृथक् कृतम् ऊर्ध्वग्रश्चरणे देव्या शिलावृक्षादिभिर्हतः दन्तमुष्टितलैश्चैव करालश्च निपातितः देवी क्रुद्धा गतापातैश्चूर्णयामाश्चोधतं वासकलं भिन्द्यपानेन वाणैस्ताम्रं तथान्धकम् उग्रस्याम् उग्रवीरं च तथैव च महाहनुं त्रिनेत्रा च त्रिशूलेन जघान परमेश्वरी बिडालस्यासिनाकायात् पातयामास वैशिरः दुर्धरं दुर्भुगं च सैन्येयमक्षयम् एवं संक्षीयमाणे तु स्वसैन्ये महिषासुरः माहिश्रेण स्वरूपेण त्रासयामास्तान् गणान् काश्चित् तुण्डप्रहारेण खुरक्षेपैस्तथा परान् लाङ्गूलताडिताश्चान्यान् शृङ्गाभ्यां च विदारितान् वेगेन कश्चित् परान् नादेन भ्रमणेन च
निःश्वास पवने नान्यान् पातयामास भूतले निपात्य प्रथमानेकम् अभ्यधावत्सोऽसुरः सिंहं हन्तुं महादेव्या कोपं चक्रे ततोऽम्बिकाः सोऽपि कोपान् महावीर्य खुरक्षुणमहीतलः शृङ्गाभ्यां पर्वतान्नुच्चाश्चिक्षेप च ननाद च वेगभ्रमणाभिक्षुण्या महीतस्य विशीर्येत् लाङ्गूलेन हतश्चाब्धि प्लावयामास सर्वतः धूतशृङ्गा विभिन्नाश्च खण्डं खण्डं ययुर्धनः श्वासानिलास्ताः सत्सो निपेतुर्नभसोचलाः इति क्रोधसमाधमापतन्तं महासुरं दृष्ट्वा सा चण्डिका कोपां तद्वदाय तथा करोत् साक्षित्वा तस्य वै पासं तं पबन्ध महासुरं तत्याजमाहिसं रूपं सोऽपि वृद्धो महामृदे ततः सिंहो भवत्सद्यो यावत् तस्याम्बिका शिरः छिन्नत्तावत् पुरुषः खड्गपाणिर्दृश्यत तत एवासु पुरुषं देवीं चिक्षेत सायिकै तं खड्गचर्मणा सार्धं तथा सोऽभून्महागजः करेण च महासिंहं तं चकर्ष जगर्ज च कर्षतस्तु करं देवीं खड्गेन निरङ्कृतत् ततो महासुरो भूयो माहेशम्भुपुरस्थितः ततैक्षोभयामास त्रैलोक्यं सचराचरं तथा क्रुद्धा जगन्माता चण्डिकापानमुत्तमं पपौ पुनः पुनश्चैव जहासारणलोचना ननरुद्राक्षुरासोऽपि बलवीर्यमुदुद्धतः विषाणाभ्यां च चिक्षेप चण्डिकां प्रति भूधरान् सा च तान् प्रहितास्तेन चूर्णयन्तीं सरोत्करै उवाच तं मदोद्धूतमुखरागाकुलाक्षरं देव्युवाच गर्ज गर्ज षडं मूढ मधु यावत् पिबाम्यहं मया तु हते त्रैव दर्शन्तासु देवता गर्जिष्यन्त्यासु देवताः ऋषिर् उवाच एवमुक्त्वा समुत्पत्य सारूढा तं महासुरं पादेनाक्रम्य कण्ठे च शूले नैनं ताडयत् ततः सोऽपि पराक्रान्तास्तया निर्मुखान् ततः अर्धनिष्क्रान्त एवासीत् देव्या वीरेण सम्प्रतः अर्धनिष्क्रान्त एवासो युद्धमानो महासुरः तथा महासेना देव्या सुरक्षित्वा निपातिता ततो हाहाकृतं सर्वं दैत्यसैन्यं ननास्तत् प्रहर्षं च परं जग्मुः सकला देवतागणाः तुष्टपुष्टां सुरादेवीं सा देवीमर्चिनी जगुर्गन्धर्वपतयो ननुश्चाप्सरोङ्गणाः ओम जय जय श्री मार्कंडेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये महिषासुरवधो नाम देव्यार्पणमस्तु महाकाल्यै नमः लक्ष्मी नमः सरस्वत्यै नमः अथ चतुर्थोऽध्यायः ओम कालाभ्राभां कटाक्षैर्कुलभयदां मौलिबद्धेन्दुरेखां शङ्खं चक्रं कृपाणं त्रिशखमपि करैरुद्वहन्तीं त्रिनेत्रां सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसां पूरयन्तीं ध्यायेत् दुर्गां जयाख्यां त्रिदश परिवृतां सेवितां सिद्धि ओम ऋषिर्वाच शक्रादयः सुरगणा निहतेति वीर्ये तस्मिन् दुरात्मनि सुरारि बले च देव्या तां तुष्टवुः प्रणतिनम्रसुरोधरांसां वाग्भिः प्रहर्षपुल्कोद्गम चारुदेहा देव्या यया ततमिदं जगदात्मशक्त्या निःशेषदेवगणशक्तिसमूहमूर्त्या तामम्बिकामखिलदेवमहर्षि पूज्यां भक्त्यानतास्मि विद्धातु शुभानिशानः यस्याः प्रभावमतुलं भगवान् अनन्तो ब्रह्मा हरश्च नहि वक्तुमलं बलं च सा चण्डिकाखिलजगत्परिपालनाय नासाय च शुभयस्य मतिं करोतु पापात्मनां कृतधियां हृदयेषु बुद्धिः श्रद्धा सतां कुलजनप्रभोस्य लज्जा तां त्वां नतास्म परिपालय देवि विश्वं किं वर्णयामतो रूपं चिन्तमेतत् किं चातिवीर्यं सुरक्षयकारि भूरि किं चाहवेश्चरितान्तवाद्भुतानि सर्वेषु देव्यसुरदेवगणादिकेषु हेतुः समस्तगतां त्रिगुणापि दोषैर्न ज्ञायसे हरिहरादिभिरप्यपारा सर्वाश्रयाखिलमिदं जगदंशभूत मव्याकृता हि परमा प्रकृतिस्त्वमाद्या यस्याः समस्तश्रुता समुदीरणेन तृप्तिं प्रयातु सकलेषु मुखेषु देवी स्वाहा शिवै पितृगणैश्च तृप्तिहेतु रुच्चार्यसेतु मत एव जनैः सुधा च या मुक्तिहेतुर्वितन्ति महाव्रतात्व मभ्यशिषे सुनियतेन्द्रिय तत्त्वसारैः मोक्षार्थिभिर्मुनिभिरस्त समस्तदोषैर् विद्यासि सा भगवती परमा हि देवी शब्दात्मिका देवी त्रयी भगवती भवभावनाय वार्ता च सर्वजगतां परमार्तिहन्त्री मेधासि देवीताखिल शास्त्रसारा दुर्गासि दुर्गभवसागरनौरसंघा श्रीकैटभारहृदयकृताधिवासा गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा ईर्षत्सहासंवलं परिपूर्णचन्द्रं बिम्बानुकारिकनिकोत्तमकान्तिकान्तम् अत्यद्भुतं प्रहर्तमात्रुखा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवी कुपितं भ्रुकुटीकराल मुद्दच्छशाङ्कसदृच्छवियन्य सद्यः प्राणान् मुमोच महिषस्तदतीव चित्रं कैर्जीविते हि कुपितान्तकदर्शनेन देवी प्रसीद परमा भवती भवाय सद्यो विनाशयति कोपोति कुलानि विज्ञातमेव दधिनैव दस्तमेतत् नीतं बलं
तस्य ते सम्मता जनपदे सुधानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्तेव निभृतात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना धर्माणि देवि सकलानि सदैव कर्म नृत्यादृतं प्रतिदिनं सुकृतीकरोति स्वर्गं प्रयाति चितो भवति प्रसादा लोकत्रयेऽपि फलदानुदेवि तेन दुर्गे स्मृता हरसभीतिमशेषजन्तो स्वस्थये स्मृता मतिमतीव शुभां ददासि दारिद्र्य दुःख भयहारिणिका तुदन्या सर्वोपकार करणाय सदा चित्ता एभिर्हतै जगतुपैति सुखं तथैते कुर्वन्तु नाम नरकाय चिराय पापं संग्राम मृत्युमधिगम्य दिवं प्रयान्तु मत्वेति नून महितान् विनिहंसि देवि दृष्टैव किं न भवति प्रकरोति भस्म सर्वासुरान् रसयत्प्रहिणोऽसि शस्त्रं लोकान् प्रयान्तु रिपोऽपि हि शस्त्रपूता इत्थं मतिर्भवति ते स्वपितेति साध्वी खड्गप्रभानिकरविस्फुरणैस्तथोग्रैः शूलाग्रकान्तनिबहेन दृशो सुराणां यन्नागता विलयमंसमदिन्दुखण्ड योग्याननं तव विलोकयतां तदेतत् दुर्वृत्तवृत्तसमनं तव देवि शीलं रूपं तदैतथ विचिन्त्यमतुल्यमन्यैः वीर्यं च हृन्त्रिहृत्रदेव पराक्रमाणां वैरस्वपि प्रकटितैव दयातु केनोपमा भवतु तेषु पराक्रमस्य रूपं च शत्रुभयकारितिहारि कुत्र चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वय्येव देवि वरदे त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समर्मूर्धनि तेऽपि हत्वा नीतादिवं रिपुगणाभयमप्यपास्तम् अस्माकमुन्मदसुरारिभवं नमस्ते शूलेन पाहि घण्टासुनेन न पाहि चापज्यानि सुनेन च प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां तथेश्वरी सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चातीर्थघोराणि ते रक्षास्मास्तथा भुवं खड्गशूलगदादेनि यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वदा ऋषिरुवाच एवं स्तुतासुरैर्दिव्यै कुसुमैर्नन्दनोद्भवैः अर्जितां जगतां धात्रीं तथा गन्धानुलेपनैः भक्त्या समस्तैस्त्रिदशैर्दिव्यैर्धूपैस्तु धूपितः प्राह प्रसाद सुमुखी समस्तान् प्रणतान् सुरान् ब्रियतां त्रिदशाः सर्वे यदस्मत्तोऽभिवाञ्छितं देवा ऊचुः भगवत्या कृतं सर्वं यदयं निहताः शत्रुस्माकं महेशासुरा यदि चापूरो देवास्त्वयास्माकं महेश्वरी संस्मृता तुम नो हिंसेथा परमापदः यस्य मर्त्यास्तवैर्भिस्त्वां स्तोस्त्यजमलानने तस्य वित्तद्धिर्विभुर्धन्दारादिसम्पदां वृद्धेस्मत्प्रसन्ना तुम भवेथा सर्वदाम्बिके ऋषिरुवाच इति प्रसारिता देवैर्जगतोऽर्थे तथात्मनः तथेत्युक्ता भद्रकाली बभूवान्तर्हृता नृप इत्येतत्कथितं भूपो सम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी पुनश्च गौरी देहात्सा समुद्भूता यथा भवत् बधाय दुष्टदैत्यानां रक्षणाय च लोकानां देवानाम् उपकारिणीं तत्शृणुस्व मयाख्यातं यथावत् कथयामि ते ह्रीं ओम जय जय श्री मार्कंडे पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये उत्तम चरित्रस्य देव्यार्पणमस्तु महाकाल्यै नमः लक्ष्मै नमः सरस्वत्यै नमः अथ पंचमोऽध्यायः विनियोगः अस्य श्री उत्तरचरित्रस्य रुद्रसिंह महासरस्वती देवता अनुष्टुप् छन्दः भीमाशक्तिः भ्रामरी बीजं सूर्यस्तत्त्वं सामवेदः स्वरूपं महासरस्वती प्रीत्यर्थे उत्तरचरित्रपाठे विनियोगः अथ ध्यानम् ॐ घण्टाशूलहलानि शङ्खमुशले चक्रं धनुः सायकं हस्ताब्जैर्दधतीं घनान्तविलसत् सीतांशुतुल्यप्रभां गौरी देहसमुद्भवां त्रिजगताम् आधारभूतां महा पूर्वामत्र सरस्वतीमनुभजे शुम्भादिदे ओम क्लीं ऋषिरुवाच पुरा सुम्भाभ्यां सुराभ्यां सचीपतेः त्रैलोक्यं यज्ञभागस्य हृता मदबलयाश्रयात् तावेव सूर्यतां तद्वद् अधिकारां तथैन्दवं कोवेर्मथयाम्यं च चक्राते वरुणस्य च तावेव पौनवर्धिं च चक्रतुवहनिकर्म च
ततो देवा विनिर्धूता भ्रष्टराज्या पराजिता हृताधिकारास्त्रिदशास्ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं संस्मरत्य प्रयाञ्जितां तयास्माकं वरो दत्तो भवतां नाशयिष्यामि तत्क्षणात् परमापदः इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरं जगमुस्तत्र ततो देवी विष्णुमाया प्रतुष्टवुः देवा ऊचुः नमो देव्ये महादेव्ये शिवायै शततं नमः। नमः प्रकृत्यै भद्रायै नियताः प्रणता स्मतां रौद्रायै नमो नित्यायै नमो गौर्यै धात्र्यै नमो नमः ज्योत्सनायै चेन्द्ररूपिण्यै सुखायै सततं नमः कल्याणे प्रणतां वृद्धे सिद्धे कुर्मो नमो नमः नैऋत्यै भूभृतां लक्ष्मी सर्वाण्यै ते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेति विधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै नमस्तस्यै या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणामधिष्ठातृ च भूतानां चाखुलेषु या भूतेषु तस्यै व्याप्तिदेव्यै नमो नमः नमस्तस्यै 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 नमो नमः स्तुतासुरैः पूर्वमभीष्टसंश्रया तथा सुरेन्द्रेण दिनेषु करोतु सानः शुभहेतुरीश्वरी शुभानि भद्राणि विहन्तु या साम्प्रतं चोद्धत दैत्यतापितैरस्माभिरीसा च सुरैर्नमस्यते या चा स्मृता तत्क्षणमेव हन्ति नः सर्वापदो भक्तविनम्र ओम ऋषिरुवाच एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्नातुमभ्यायतो ये जानभ्यां नृपनन्दनं साब्रवीतान् सुरान् शुभ्रूर्भवद्भिः स्तूयतेऽत्र का शरीरकोशास्तस्याः समुद्भूता विवृक्षवाः स्तोत्रं देवैः समेतैः समरे निशुम्भेन पराजितैः शरीरकोशाद्य तस्याः पार्वत्या निःसृताम्बिका कौशिकेति समस्तेषु ततो लोकेषु गीयते तस्यां निर्गतायां तो कृष्णा भूत्सापि पार्वती कालकेति समाख्याता हिमाचल कृताश्रया ततो अंबिकां परम रूपं बिभ्राणां सुमनोहरं ददरश्चण्डो मुण्डश्च भृत्यो सुम्नसुम्भयो ताभ्यां शुम्भाय चाख्याता अतीव सुमनोहरा काप्यास्ते स्त्री महाराज भासेन्तीं हिमांचल नैव तादृत् क्वचिद् रूपं दृष्टं केनचिदुत्तमं ज्ञायतां काप्यसो देवी गृह्यतां च सुरेश्वर स्त्रीरत्नमत्रिचावङ्गीं द्योत्यन्तीं दिशत्युषा सा तु तिष्ठद्वैतेन्द्रे तां भवान् द्रष्टुमर्हति यानि रत्नानि मणयो गजस्वादीनि वै प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतं भ्रान्ति ते गृहे एरावतः समानीतो गजरन्त्रं पुरन्दरात् विमानं हंससंयुक्तम् एततिष्ठत्येङ्गडे रत्नभूतं इहानीतं यथा सीवेद्वधु किञ्जल्किनी ददौ चाब्धिर्मालाममलान् पङ्कजां छत्रं ते वारुणं गेहे काञ्चन स्रावे तिष्ठति यः पुरासीत् प्रजापतेः मृत्योरुत्क्रान्तिदानाम शक्तिरेष त्वया हृता पासः सलिलराजस्य भ्रातुस्तव परिग्रहे निशुम्भस्याब्धिजाताश्च समस्ता रत्नजातयः वह्निरपि ददौ दुभ्यम् अग्निशौचे च वाससि एवं दैत्रेण रत्नानि समस्तानि हृतानि ते
स्त्रीरत्नमेषा कल्याणी त्वया कस्मानि गृह्यते ऋषिरुवाच निशम्येत वचा शुम्भास तदा चण्डमुण्डयो प्रेषयामास सुग्रीवं दूतं देव्या महासुरम् चेति च वक्तव्या सा गत्वा वचनान् मम यथा चाद्वेति सम्प्रीत्या तथा कार्यं त्वया लघु सा तत्र गत्वा यत्रास्ते शैलोद्देशेति शोभने सा देवीं तां ततः प्राहस् लक्षणं मधुरया गिरया उवाच देवी दैत्येश्वरः शुम्भस्त्रैलोक्ये परमेश्वरः दूतोऽहं प्रेरितस्तेन त्वत्सकाशमिहागतः अव्याहताज्ञः सर्वासु यास्तसा देवयोनिषु निरिताखिलदैत्यारी मम त्रैलोक्यमखिलं देव मम देवावसानुगाः यज्ञभागानहं सर्वानुपासनां पृथक् पृथक् त्रैलोक्ये वररत्नानि मुमस्यानि शेषतः तथैव गजरत्नं च हृत्वा देवेन्द्रवाहनम् यानि चान्यानि देवेषु गन्धर्वेषु रगेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने स्त्रीरत्नभूता त्वां देवी लोके मन्यामहे वयं सा त्वमस्मानुपागच्छ यतो रत्नभुजो वयं मां वा ममानुगुजं वापि न शुम्भमरुविक्रमं भजतं चञ्चलापाङ्गी रत्नभूतानि वै यशः परम् ऐश्वर्यमतुलं प्राप्यसे मत्परिग्रहात् एतद्बुद्ध्या समालोच्य मत्परिग्रहतां व्रज ऋषिरुवाच इत्युक्ता सा तदा देवी गम्भीरान्ता स्मिता जगौ दुर्गा भगवती भद्रा वैदं धारयते जगद्देव्य उवाच सत्यमुक्तं त्वया नात्र मिथ्या किञ्चित् त्वयोदितं त्रैलोक्याधिपति शुम्भो शुम्भश्चापि किं त्वत्र यत् प्रतिज्ञातम् श्रूयताम् अल्पबुद्धित्वा प्रतिज्ञा या कृता पुरा यो मां जयति संग्रामे यो मे दर्पविवो होति यो मे प्रतिपलो लोके समे भर्ता भविष्यति तदा गच्छत् शुम्भोऽत्र न शुम्भो वा महासुरः मां जित्वा किंचनेनात्र पाणिं गृह्णातु मे लघुदूत उवाच अवलिप्तासु मय्य त्वं देवी ब्रूहिमा घृतः त्रैलोक्ये कः पुमास्तिष्ठेदग्रे शुम्भनिशुम्भयोः अन्येषामपि दैत्यानां सर्वे देवा न युधिः तिष्ठन्ति सम्मुखे देवी किं पुनः स्त्री त्वमेकिकाः शुम्भादीनां कथं तेषां स्त्री प्रयास्य सम्मुखं सा त्वं गक्षमयी उक्ता पार्श्वं शुम्भनिशुम्भयोः केशाकर्षण निर्धूत गौरवामा गमिष्यसि देव्युवाच एवमेतद्बली शुम्भो निशुम्भश्चाति वीर्यवान् किं करोमि प्रतिज्ञां यदनालोचिता पुरा सा त्वं गक्षमयोक्तं ते यदेतत्सर्वमादृतः तरा चक्ष्वा सुरेन्द्राय सा च युक्तं करोतु तत् ॐ जय जय श्री मार्कण्डेय पुराणे सावर्णिके मनुन्तरे देवी महात्म्ये अथ पंचमो देव्यार्पणमस्तु महाकाल्यै नमः लक्ष्म्यै नमः सरस्वत्यै नमः अथ षष्ठोऽध्यायः ॐ नागाधीश्वरविष्टरां फणिफणो तंसोरुरत्नावलीं भास्वद्देहलतां दिवाकरनिभां नेत्रत्रयोद्भासितां माला कुम्भकपालनीरजकरां चन्द्रार्धचूडां परां सर्वज्ञेश्वरभैरवाङ्कनिलयां पद्मावतीं चिन्तये ॐ ऋषिरुवाच इत्याकर्णवचो देव्याः सा दूतोऽमर्षपूरितः समाचष्ट समागम्य दैत्यराजाय विस्तरात् तस्य दूतस्य तद्वाक्यम् आकर्ण्यासुराट् ततः सक्रोधः प्राह दैत्यानां धिपं धूम्रलोचनः तमाने बलाद्दुष्टां केशाकर्णो बिहुलां तत्परित्राणदः कैश्चित् सा हन्तव्यो मरो वापि यक्षो गन्धर्व एव वा ऋषिरुवाच